ఓం శ్రీమాత్రే నమః. దేవీనారాయణం దశకం 22. శ్రియః పతిర్గోములమూత్ర నందిని అస్తప్రభో గోపకులే విషణ్ణః కృష్ణాభిదో వత్సబకాదిభీతో రుదన్ సదా దేవి నినాయ బాల్యం హయ్యంఘవీనం అధితం పయశ్చ गोपीर्विलज्जः सततं ययाचे सचाम्बया घोरसचौर्यचुञ्चुः उलूखले पाशवरेण बद्धः वनेषु भीमातपशुष्कगात्रो गाश्चारयन् कण्टकविद्धपादः वन्याम्भुपायी फलमूलभक्षी दिने दिने ग्लानिमवाप कृष्णः दैवेन मुक्तः स च गोपदास्याद् अक्रूरनीतो मधुरं प्रविष्टः कंसं निहत्यापि हताभिलाषः तत्रोग्रसेनस्य बभूव दासः दृष्ट्वा जरासन्धचमों भयेन सबन्धुमित्रो मधुरं विहाय धावन् कथाचित् बहुदुर्गमार्तः सद्वारकाद्वीपपुरं विवेश सरुक्मिणीं जाम्बवती च भामां कन्यस्तथा द्व्यष्टसहस्रमान्यः समुद्वहन् सस्मितनर्मलापः क्रीडामृगोऽभूत् सततं वधूनां सदस्युवृत्तिस्त्रिदवाजहार भामानियुक्तः सुरपारिजातं सत्याचतं घोवृषवत्सरोषं बद्ध्वा तरोधोर्वचसा अभ्यषिञ्चत् श्रीनारदायाति धये तया सा दत्तोऽधमुक्तो मुनिना च नीतः ततस्तया स्मै कनकं प्रदाय पुनर्गृहीतस्त्रवयापमौनम् सूतिगृहाद्भीष्मकजासुते सा प्रद्युम्ननाम्नीश्वरि शम्भरेण हृदे शिशो नर्मधिताभिमाना उच्चैरुधं स्वां शरणं प्रपन्नः पुत्रार्थिनीं जाम्बवतीम् अपुत्रां सतोषयिष्यन्नुपमन्युशिष्यः मुण्डी च दण्डी च शिवस्य शैले मन्त्रं जपन् घोरतपश्चकार वरेण भर्गस्य दशात्मजान्सा प्रासूत सर्वा दयिताश्च शौरेः तथैव लब्ध्वा ससुतायुतानि सुखं न लेभे निजकर्मदोषात् शापाद्रुहीणां धृतराष्ट्रपत्न्या च अन्योन्यवैरेण कृताः वेषु सर्वे हता हन्तकुलं यधूनां महत्प्रदग्धं वनमग्निनेव व्याधेषु विद्धो मृतिमापकृष्णः कुशस्थले चाब्दिजलाप्लुताभूत् हाजह्रिरेधस्युभिरेण साष्टावक्रस्य शापेन युधुश्रियश्च एवं हरिः कर्मफलान्यभुङ्क्ता न कोऽपि मुच्येत च कर्मबन्धात् दुःखं त्वद्भक्तस्य सुदुस्सहं स्याद् भक्तस्य ते तत्सुसहं भवेच्च जानास्यहं ते पदयोरभक्तः भक्तो नु किं वेति न चैव जाने त्वं सर्वशक्ता कुरु मां सुशक्तं सर्वत्र भूयोऽपि शिवे नमस्ते कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणी नमोस्तुते। जय आदिपराशक्ति की जय। जय कामाक्षी। ओम श्रीमात्रे नमः।